नरसिंह, भगवान का यह शत्रु मारण मंत्र सुनते ही आपके सभी शत्रुओं का सर्वनाश हो जाएगा, क्योंकि शत्रु विचारधारा वाले लोग जिस प्रकार किसी भले इंसान को प्रताड़ित करके दुखी देखना चाहता है, नरसिंह भगवान ठीक उसी प्रकार उस दुष्ट शत्रु को उसके कर्मों का फल देना प्रारंभ कर देंगे। भक्तों, अगर आपका शत्रु आपको हमेशा दुखी देखना चाहता है, जिस धन को आपने मेहनत से अर्जित किया है और उस धन को आपका शत्रु बेईमानी छल कपट करके हड़प लेना चाहता है या हड़प चुका है, आपके प्राणों की आहुति लेना चाहता है, तो भगवान नरसिंह के इस मंत्र उच्चारण पाठ को सच्ची श्रद्धा भाव से श्रवण करके उन सभी दुष्ट शत्रुओं से शीघ्र मुक्ति पा सकते हैं, क्योंकि यह मंत्र भगवान नरसिंह को बहुत प्रिय है। भक्तों, जो भी भक्त इस मंत्र उच्चारण पाठ को सच्ची श्रद्धा भाव से पूरा 108 बार श्रवण करते हैं, उनके जीवन से शत्रुओं का पलायन और सभी सुखों की प्राप्ति शीघ्र होता है। अगर आप भी इस मंत्र उच्चारण पाठ में शामिल होना चाहते हैं तो इतना जरूर करें। मंत्र उच्चारण पाठ को सुनते समय नरसिंह भगवान का ध्यान करते हुए सभी शत्रुओं से मुक्ति और सभी मनोकामनाएं को पूर्ण करने की विनती भगवान नरसिंह से करते हुए संख्या के अनुसार मंत्र उच्चारण पाठ को पूरा 108 बार जरूर सुने। भगवान नरसिंह आपके जीवन से सभी प्रकार के शत्रुओं को दूर करके आपकी सभी मनोकामनाएं की पूर्ति करना शीघ्र प्रारंभ कर देंगे, क्योंकि भगवान नरसिंह का यह बहुत प्रिय, बहुत ही प्रभावशाली और चमत्कारी मंत्र है। सच्ची श्रद्धा भाव से श्रवण करें। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलित ग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलित ग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलित ग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलित ग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलित ग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलित ग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं। नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं। नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराणपरात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराणपरात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराणपरात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराणपरात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराणपरात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराणपरात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराणपरात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराणपरात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराणपरात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं। नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत नृसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत निरसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत निरसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत निरसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत निरसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत निरसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत निरसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत निरसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः। ध्यानत निरसिंहं तरुणा नेत्र सीताभुजां ज्वलितग्रवम् अनादिमध्यामजं पुराण परात् परे समं जगत् निधानम्। ॐ उग्रं वीरं महाविष्णुं सर्वतोमुखं नृसिंहं भीषणभद्रं मृत्युं नमाम्। ॐ निर्मनरसिंहा शत्रुबलवीय नमः।